ब्रह्मपुराणं त्रिचत्वारिंशदधिकद्विशततमोऽध्यायः वसिष्ठं प्रति मोक्षधर्मविषयको जनकप्रश्नः। जनक उवाच, अक्षरक्षरयोरेष द्वयोः सम्बन्ध इष्यते, स्त्रीपुंसयोर्वा सम्बन्धः स वै पुरुष उच्यते। ऋते तु पुरुषं नेह स्त्रीगर्भान् धारयत्युत, ऋते स्त्रियं न पुरुषो रूपं निर्वर्तते तथा। अन्योन्यस्याभिसम्बन्धात् अन्योन्यगुणसंश्रयात् रूपं निर्वर्तयेद्येतत् एवं सर्वासु योनिषु। सत्यर्थम् अतिसंयोगात् अन्योन्यगुणसंश्रयात् ऋतौ निर्वर्तते रूपं तद्वक्ष्यामि निदर्शनम्। ये गुणा पुरुषस्येह ये च मातुर्गुणास्तथा, अस्ति स्नायु च मज्जा च जानीम पितृतो द्विज। त्वं मां स शोणितं चेति मातृजान्यनो शुश्रुम, एवमेतद्विजश्रेष्ठ वेदशास्त्रेषु पठ्यते। प्रमाणं यच्च वेदोक्तं शास्त्रोक्तं यच्च पठ्यते, वेदशास्त्रप्रमाणं च प्रमाणं तत्सनातनम्। एवमेवाभिसम्बन्धौ नित्यं प्रकृतिपुरुषौ, यच्चापि भगवंस्तस्मान् मोक्षधर्मो न विद्यते। अथवान् अन्तरकृतं किञ्चिदेव निदर्शनम्। तन्ममाचक्ष्वतत्त्वेन प्रत्यक्षो ह्यसि सर्वदा, मोक्षकामा वयं चापि काङ्क्षामो यदनामयम्। अजेयमजरं नित्यम् अतीन्द्रियमनीश्वरम्। वसिष्ठ उवाच, यदेतदुक्तं भवता वेदशास्त्रनिदर्शनम्, एवमेतद्यथा वक्ष्ये तत्त्वग्राही यथा भवान्। धार्यते हि त्वया ग्रन्थ उभयोर्वेदशास्त्रयोः, न च ग्रन्थस्य तत्त्वज्ञो यथा तत्त्वं नरेश्वर। यो हि वेदे च शास्त्रे च ग्रन्थधारणतत्परः, न च ग्रन्थार्थतत्त्वज्ञस्तस्य तद्धारणं वृथा। भारं स वहते तस्य ग्रन्थस्यार्थं न वेत्ति यः, यस्तु ग्रन्थार्थतत्त्वज्ञो नास्य ग्रन्थागमो वृथा। ग्रन्थस्यार्थं स पृष्टस्तु मादृशो वक्तुमर्हति, यथा तत्त्वाभिगमनात् अर्थं तस्य स विन्दति। न यः समुत्सुखः कश्चित् ग्रन्थार्थं स्थूलबुद्धिमान्, स कथं मन्दविज्ञानो
ग्रन्थं वक्ष्यति निर्णयात् अज्ञात्वा ग्रन्थतत्त्वानि वादं यः कुरोति नरः लोभात् वाप्यथ वादम्भात् स पापी नरकं व्रजेत् निर्णयं चापि चिद्रात्मा न तद्वक्ष्यति तत्त्वतः सोऽपि हास्यार्थतत्त्वज्ञो यस्मान्नैवात्मवानपि तस्मात् त्वं शृणु राजेन्द्र यथैतत् अनुदृश्यते यथा तत्त्वेन साङ्ख्येषु योगेषु च महात्मसु यदेव योगा पश्यन्ति किं तदनुगम्यते एकं साङ्ख्यं च योगं च यः पश्यति स बुद्धिमान् त्वं मां संहृधिरं मेदः पित्तं मज्जास्ति स्नायु च एतैदैन्द्रियकं तत् यद्भवान् नित्थमात्थत्मा एतैदैन्द्रियकं तत् यद्भवान् नित्थमात्थमाम् द्रव्याद्रव्यस्य निर्वृत्तिरिन्द्रियादिन्द्रियं तथा देहाद्देहमवाप्नोति बीजाद्बीजं तथैव च निरिन्द्रियस्य बीजस्य निर्द्रव्यस्यापि देहिनः कथं गुणा भविष्यन्ति निर्गुणत्वान्महात्मनः गुणा गुणेषु जायन्ते तत्रैव विरमन्ति च एवं गुणा प्रकृतिजा जायन्ते न च यान्ति च त्वं मां संहृधिरं मेदः पित्तं मज्जास्ति स्नायु च अष्टौ तान्यथ शुक्रेण जानीहि प्रकृतेन वै पुमांश्चैव स्त्रीलिङ्गं प्राकृतं स्मृतं वायुरेष पुमांश्चैव रस इत्यभिधीयते अलिङ्ग प्रकृतिर्लिङ्गैरुपलभ्यति सात्मजैः यथा पुष्पफलैर्नित्यं मूर्तं च मूर्तयस्तथा एवमप्यनुमानेन स लिङ्गमुपलभ्यते पञ्चविंशतिकस्तात् लिङ्गेषु नियतात्मकः अनादिनिधनोऽनन्तः सर्वदर्शनकेवलः केवलं त्वभिमानित्वात् गुणेषु गुण उच्यते गुणा गुणवतः सन्ति निर्गुणस्य कुतो गुणाः तस्मादेवं विजानन्ति ये जना गुणदर्शिनः यदा त्वेष गुणानि तान् प्राकृतान् अभिमन्यते तदा स गुणवानेव गुणभेदान् प्रपश्यति यत्तद्बुद्धे परं प्राहुः साङ्ख्ययोगं च सर्वशः बुध्यमानं महाप्राज्ञाः प्रबुद्धपरिवर्जनात् अप्रबुद्धं यथा व्यक्तं स्वगुणैः प्राहुरीश्वरं निर्गुणं चेश्वरं नित्यं अधिष्ठात् तारमेव च प्रकृतेश्च गुणानां च पञ्चविंशतिकम्बुधाः
सांख्ययोगे च कुशला बुध्यन्ते परमैषिणः यदा प्रबुद्धमव्यक्तम् अवस्तात्तन नीरवः बुध्यमानं न बुध्यन्ते वगच्छन्ति समं तदा। एतन्निर्दर्शनं सम्यं न सम्यग् अनुदर्शनं बुध्यमानं प्रबुध्यन्ते द्वाभ्यां प्रथगरिं दम बुध्यमानं प्रबुध्यन्ते द्वाभ्यां पृथगरिन्दम परस्परे नैतदुक्तं क्षराक्षरनिदर्शनम् एकत्वमक्षरं प्राहुर्नानात्वं क्षरमुच्यते पञ्चविंशतिनिष्ठोऽयं तदा सम्यक् प्रचक्षते एकत्वदर्शनं चास्य नानात्वं चास्य दर्शनं तत्त्ववित्तत्वयोरेव पृथगेतन्निदर्शनं पञ्चविंशतिभिस्तत्त्वं तत्त्वमाहुर्मनीषिणः। निस्तत्त्वं पञ्चविंशस्य परमाहुर्मनीषिणः वर्ज्यस्य वर्ज्यमाचारं तत्त्वं तत्त्वात् सनातनम्। करालजनक उवाच नानात्वैकत्वम् इत्युक्तं त्वयैतद्विजसत्तम पश्यत् अस्ति तद्धि संदिग्धम् एतयोर्वै निदर्शनम् तथा बुद्ध प्रबुद्धाभ्यां बुध्यमानस्य चानघ स्थूलबुद्ध्या न पश्यामि तत्त्वमेतन्न संशयः। अक्षरक्षरयोरुक्तं त्वया यदपि कारणम् तदप्यस्थिरबुद्धित्वात् प्रणष्टमिव मे नघ तदेतच्छ्रोतुमिच्छामि नानात्वैकत्वदर्शनं द्वन्द्वं चैवानिरुद्धं च बुध्यमानं च तत्त्वतः विद्या विद्ये च भगवन् अक्षरं क्षरमिव च साङ्ख्ययोगं च कृत्स्नेन बुद्धा बुद्धिं पृथक् पृथक्। वसिष्ठ उवाच हन्तते सम्प्रवक्ष्यामि यदेतदनुपृच्छसि योगकृत्यं महाराज पृथगेव शृणुष्व मे। योगकृत्यं तु योगानां ध्यानमेव परं बलं तच्चापि द्विविधं ध्यानम् आहुर्विद्याविदो जनाः एकाग्रता च मनसः प्राणायामस्तथैव च प्राणायामस्तु सगुणो निर्गुणो मानसस्तथा मूत्रोत्सर्गे पुरीषे च भोजने च नराधिप द्विकालं नोपभुञ्जीत शेषं भुञ्जीत तत्परः। इन्द्रियाणीन्द्रियार्थेभ्यो निवर्त्य मनसा मुनिः दशद्वादशभिर्वापि चतुर्विंशात् परं यतः सच्चोदनाभिर्मतिमान् आत्मानं चोदयेधथ तिष्ठन्तमजरं तं तु यत्तदुक्तं मनीषिभिः। विश्वात्मा सततं ज्ञेय इत्येवम् अनुशुश्रुम
द्रव्यं ह्यहीनमनसो नान्यथेति विनिश्चयः। विमुक्त सर्वसंगेभ्यो लघ्वाहारो जितेन्द्रियः। पूर्वरात्रे प्रार्धे च धारयित मनो हृदि। पूर्वरात्रे परार्धे च धारयित मनो हृदि। स्थिरीकृत्येन्द्रियग्रामं मनसा मिथिलेश्वर। मनोबुद्ध्या स्थिरं कृत्वा पाषाण इव निश्चलः। स्थानुवच्चाप्य कंप्यः स्यात् आरुवच्चापि निश्चलः। स्थानुवच्चाप्य कंप्यः स्यात् दारुवच्चापि निश्चलः। बुद्ध्या विधि विधानज्ञस्ततो युक्तः तं प्रचक्षते। न शृणोति न चाघ्राति न च पश्यति किंचन। न च स्पर्शं विजानाति न च संकल्पते मनः। न चापि मन्यते किंचन न च बुद्धेत काष्ठवत्। तदा प्रकृतिमापन्नं युक्तमाहुर्मणीषिणः। न भाति ही यथा दीपो दीप्तिस्तद्वच्च दृश्यते। निलिङ्गश्चाधश्चोर्ध्वं च तिर्यगतिमवाप्नुयात्। तदा तदुपपन्नश्च यस्मिन् दृष्टे च कथ्यते। हृदयस्थोऽन्तरात्मेति ज्ञेयो ज्ञस्तात् मद्विधैः। निर्धूम इव सप्तार्चेरादित्य इव रश्मिवान्। वैद्युतोऽग्निरिवाकाशे पश्यत्यात्मानमात्मनि। यं पश्यन्ति महात्मानो धृतिमन्तो मनीषिणः। ब्राह्मणा ब्रह्म योनिस्था योनिमं मृतात्मकम्। तदेवाह्वरणुभ्योऽणु तन्महद्भ्यो महत्तरम्। सर्वत्र सर्वभूतेषु ध्रुवं तिष्ठ न दृश्यते। बुद्धिद्रव्येन दृश्येन मनोदीपेन लोककृत्। महतस्तमसस्तात् पारे तिष्ठन्न तामसः। तमसो दूर इत्युक्तस्तत्त्वज्ञैर्वेदपारगैः। विमालो विमतश्चैव निर्लिङ्गो लिङ्गसंज्ञकः। योग एष हि लोकानां किमन्यत् योगलक्षणम्। एवं पश्यन् प्रपश्येत आत्मानमजरं परम्। योगदर्शनमेतावत् उक्तं ते तत्त्वतो मया। साङ्ख्यज्ञानं प्रवक्ष्यामि परिसङ्ख्यानि दर्शनम्। अव्यक्तमाहो प्रज्ञानं परां प्रकृतिमात्मनः। तस्मान् महत्समुत्पन्नं द्वितीयं राजसत्तम। अहङ्कारस्तो महत् तृतीये इति न श्रुतम्। पञ्चभूतान्यहङ्कारात् आहुः साङ्ख्यात्मदर्शिनः। एता प्रकृतयस्त्वष्टौ विकाराश्चापि षोडश। पञ्च चैव विशेषाश्च तथा पञ्चेन्द्रियाणि च। एतावदेव तत्त्वानां साङ्ख्यमाहुर्मणीषिणः। सांख्ये सांख्य विधानज्ञा नित्य
नित्यं साङ्ख्यपथे स्थिताः यस्मात् अधभिजायेत तत्तत्रैव प्रलीयते लीयन्ते प्रतिलोमाणि गृह्यन्ते चान्तरात्मना आणुलोम्येन जायन्ते लीयन्ते प्रतिलोमतः गुणागुणेषु सततं सागरस्योर्मयो यथा सर्गप्रलय एतावान् प्रकृतेर्नृपसत्तम एकत्वं प्रलये चास्य बहुत्वं च तथा सृजि एवमेव च राजेन्द्र विज्ञेयं ज्ञानकोविदैः अधिष्ठातारमव्यक्तम् अस्याप्येतन्निदर्शनम् एकत्वं च बहुत्वं च प्रकृतेरणुतत्त्ववान् एकत्वं प्रलये चास्य बहुत्वं च प्रवर्तनात् बहुधात्मा प्रकुर्वीत प्रकृतिं प्रसवात्मिकान् तच्च क्षेत्रं महानात्मा पञ्चविंशोऽधि तिष्ठति अधिष्ठातेति राजेन्द्र प्रोच्यते यति सत्तमैः अधिष्ठानाधधिष्ठाता क्षेत्राणामिति न श्रुतम् अधिष्ठानाधधिष्ठाता क्षेत्राणामिति न श्रुतम् क्षेत्रं जानाति चाव्यक्तम् क्षेत्रज्ञ इति चोच्यते अव्यक्तिके पुरे शेते पुरुषश्चेति कथ्यते अन्यदेव च क्षेत्रं स्यात् अन्य क्षेत्रज्ञ उच्यते क्षेत्रमव्यक्त इत्युक्तं ज्ञातारं पञ्चविंशकम् अन्यदेव च ज्ञानं स्यात् अन्यज्ञेयं तदुच्यते ज्ञानमव्यक्तम् इत्युक्तं ज्ञेयो वै पञ्चविंशकः अव्यक्तं क्षेत्रमित्युक्तं तथा सत्त्वं तथेश्वरम् अनीश्वरमत्तत्त्वं च तत्त्वं तत्पञ्चविंशकम् साङ्ख्यदर्शनमेतावत् परिसङ्ख्या न विद्यते सङ्ख्या प्रकुरुते चैव प्रकृतिं च प्रवक्ष्यते चत्वारिंशच्चतुर्विंशत् प्रतिसङ्ख्याय तत्त्वतः सङ्ख्यासहस्रकृत्या तु निस्तत्त्वपञ्चविंशकः पञ्चविंशत् प्रबुद्धात्मा बुध्यमान इति श्रुतः यदा बुध्यति आत्मानं तदा भवति केवलः सम्यग्दर्शनमेतावद्भाषितं तव तत्त्वतः एवमेतद्विजानन्तः साम्यतां प्रति यान्त्युत सम्यग् निर्दर्शनं नाम प्रत्यक्षं प्रकृतिस्तथा सम्यग् निदर्शनं नाम प्रत्यक्षं प्रकृतिस्तथा गुणवत्वाद्यथैतानि निर्गुणेभ्यस्तथा भवेत् नत्वेवं वर्तमानानाम् आवृत्तिर्वर्त तते पुनः विद्यते क्षरभावश्च न परस्परमव्ययम् पश्यन्त्यम् अत यो येन सम्यक्तेषु च दर्शनं ते व्यक्तिं प्रतिपद्यन्ते पुनः पुनररिन्दम
सर्वमेतत् विजानन्तो न सर्वस्य प्रबोधनात् व्यक्तिभूता भविष्यन्ते व्यक्तस्यैवानुवर्तनात् सर्वमव्यक्तमित्युक्तम् असर्वपञ्चविंशकः य एवम् अभिजानन्ति न भयं तेषु विद्यते य एवमभिजानन्ति न भयं तेषु विद्यते इति श्रीब्राह्मे महापुराणे त्रिचत्वारिंशत् अधिक द्विशततमोऽध्यायः।